प्रज्ञाविवर्धनकार्तिकेयस्तोत्रं। स्कन्द उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्रिनन्दनः स्कन्दः कुमारः सेनानीः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः कोञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धः सारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीश पूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः 28 नामानि मदीयानीति यः पठेत् प्रत्यूषे श्रद्धया युक्तो मूको वाचस्पतिर्भवेत्। महामन्त्रमयानीति मम नामानुकीर्तिनं महाप्रज्ञाम् आप्नोति नात्र कार्या विचारण इति श्री रुद्रयामाले प्रज्ञाविवर्धनाख्यं श्रीमत् कार्तिकेयस्तोत्रम्।